वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वदरुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धं सारवद्विश्वतोमुखम् अल्पाक्षरम् असन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। स्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते उक्तानुक्तादुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञा मनीषिणः। सङ्ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः। प्रत्यया शिवसूत्राणि आदेशा आगमस्तथा प्रत्यया शिवसूत्राणि आदेशागमस्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः। धातुपाठो गणपाठ उपदेशा प्रकीर्तिताः। तिप्तस्थि तिप्तस्थि सिद्धस्थ सिद्धस्थ मिप्पस्मस् विवस्मस् ता आतां च ता आतां झ थास् आथां ध्वम् तास् आथां ध्वम् इट् वहि मगिङ् ईट् वहि महिङ् तीतः अन्ति ईतः अन्ति तीतः थ सीतः थ मीवः मह मीवः मह ते इते अन्ते ये इते अन्ते से इथे द्वे से इथे द्वे ये वहे महे ये वहे महे भवति भवतः भवन्ति भवति भवतः भवन्ति भवसि भवतः भवथ वसि भवतः भवथ भवामि भवावः भवामः
भवामि भवावः भवामः लभते लभेते लभन्ते लभते लभेते लभन्ते लभसे लभेते लभद्वे लभसे लभेते लभद्वे लभे लभावहे लभामहे लभे लभावहे लभामहे करोति कुरुतः कुर्वन्ति करोति कुरुतः कुर्वन्ति करोषि कुरुतः कुरुथ करोषि कुरुतः कुरुथ करोमि कुर्वः कुर्मः करोमि कुर्वः कुर्मः कुरुते कुर्वते कुर्वते कुरुते कुर्वाते कुर्वते कुरुषे कुर्वाथे कुरुध्वे कुरुषे कुर्वाते कुरुध्वे कुर्वे कुर्वहे कुर्महे कुर्वे कुर्वहे कुर्महे तकाराताम् अन् सकारताम् अन्न सकारातं त सकारतं त अम्भम तं वाम त इताम् अन्त ता इताम् अन्त थाः इतां त्वम् ताः इत्थां ध्वम् ईमहि महि वहीमहि अभवत् भवताम् अभवन् भवत् अभवताम् अभवन् अभवः अभवतम् अभवत भवः अभवतम् अभवत अभवम् अभवाव अभवाम भवम् अभवाव अभवाम अलभत अलभेताम् अलभन्त लभत अलभेताम् अलभन्त अलभताः अलभेताम् अलभध्वम् लभथाः अलभेताम् अलभध्वम् अलभे अलभावहि अलभामहि अलभे अलभावहि अलभामहि अकरोत् अकुरुताम् अकुर्वन् करोत् अकुरुताम् अकुर्वन् अकरोः अकुरुतम् अकुरुत करोः अकुरुतम् अकुरुत अकरवम् अकुर्व अकुर्म करवम् अकुर्व अकुर्म अकुरुत अकुर्वाताम् अकुर्वत कुरुत अकुर्वाताम् अकुर्वत अकुरुताः अकुर्वाताम् अकुरुध्वम् कुरुथाः अकुर्वाथाम् अकुरुध्वम् अकुर्वी अकुर्वहि अकुर्महि कुर्वी अकुर्वहि अकुर्महि अस्ति स्तः सन्ति अस्ति स्तः सन्ति असि स्तः स्त सि स्तः स्थ अस्मि स्वः स्मः अस्मि स्वः स्मः आसीत् आस्ताम् आसन् आसीत् आस्ताम् आसन् आसीः आस्तम् आस्त आसीः आस्तम् आस्त आसम् आस्व आस्म आसम् आस्व आस्म तु तामन्तु तु ताम् अन्तु तं त तं त आनि आव आम आनि आव आम तामितामन्ताम् ताम् इताम् अन्ताम् स्व इथां ध्वम् स्व इत्थां ध्वम् ऐ आवहै आमहै ऐ आवहै आमहै भवतु भवतां भवन्तु भवतु भवतां भवन्तु भव भवतं भवत भवतं भवत भवानी भवाव भवाम भवानि भवाव भवाम लभतां लभेतां लभन्ताम् लभतां लभेतां लभन्तां लभस्व लभेतां लभध्वम् भस्व लभेतां लभध्वम् लभै लभावहै लभामहै लभै लभावहै लभामहै करोतु कुरुतां कुर्वन्तु करोतु कुरुतां कुर्वन्तु करोः कुरु कुरुतं कुरुथ कुरुतं कुरुत करवाणि करभाव करभाम करवाणि करवाव करवाम कुरुतां कुर्वातां कुर्वताम् कुरुतां कुर्वातां कुर्वताम्
कुरुष्व कुर्वाथां कुरुध्वम् कुरुष्व कुर्वध्वं कुरुध्वम् करवै करवावहै करवामहै करवाय करवावहै करवामहै ईतीताम् ईयुः ईताम् ईयुः ईहि ईतम् ईत ईः ईतम् ईत इयम् इव ईम इयम् इव ईम ईत ईहाताम् ईरन् ईत ईयाताम् ईरन् ईद्भाह ईहाताम् ईध्वम् ईथाः ईयाथम् ईध्वम् ईय ईवहि ईमहे ईय ईवहि ईमहि भवेद्भवेताम् भवेयुः भवेत् भवेताम् भवेयुः भवेः भवेतम् भवेत भवेः भवेतम् भवेत भवेयम् भवेव भवेम भवेयम् भवेव भवेम लभेत लभेयाताम् लभेरन् भेत लभेयाताम् लभेरन् लभेताः लभेयाताम् लभेध्वम् लभेथाः लभेयाथाम् लभेध्वम् लभेय लभेवहि लभेमहि लभेय लभेमहि लभेमहि कुर्यात् कुर्याताम् कुर्युः क्रियात् क्रियाताम् कुर्युः कुर्याः कुर्यातम् कुर्यात क्रियाः कुर्यातम् कुर्यात् कुर्याम् कुर्याव कुर्याम क्रियाम् कुर्याव कुर्याम कुर्वीत कुर्वीयाताम् कुर्वीरन् कुर्वीत कुर्वीयाताम् कुर्वीरन् कुर्वीताः कुर्वीयाताम् कुर्वीध्वम् कुर्वीथाः कुर्वीयाथाम् कुर्वीध्वम् कुर्वीय कुर्वीमहि कुर्वीमहि कुर्वीय कुर्वीवहि कुर्वीमहि अस्तु स्ताम् सन्तु स्तुस्तां सन्तु एधिस्तंस्त येधिस्तंस्ता असानि असाव असाम सानि असाव असाम स्यात् स्याताम् स्युः स्यात् स्यातं स्युः स्याः स्यातम् स्याथ स्याः स्यातं स्यात् स्याम् स्याव स्याम स्यां स्याव स्याम अथ तृतीयोऽध्यायः प्रथमः पादः अथ तृतीयोऽध्यायः प्रथमः पादः एकपञ्चाशत्तमः सूत्रम् नोणयति ध्वनयत्येलयत्यर्दयतिभ्यः दोनयति ध्वनयत्येलत्यर्धयतिभ्यः अस्य तिवक्तिख्यादिभ्योऽङ् अस्यति वक् अस्यति वक्तिक्यादिभ्यो लिपिसिचिह्वश्च लिपिसिचिह्वश्च आत्मनेपदेष्वन्यतरस्याम् आत्मनेपदेशून्यतरस्याम् पुषादिद्युतादृदितः परस्मैपदेषु उषादिद्युक्ताद्रलतितः परस्मैपदेषु सर्दिशास्त्यर्थिभ्यश्च सार्थिशास्त्यर्थिभ्यश्च इरितो वा ऋतो वा जुरुस्तम्भो मृचु म्लचु ऋचु ग्लचु ग्लुञ्चु श्विभ्यश्च ज्रैस्तम्भो मृचु मृचु म्लुचु गुरुचु ग्लुचु ग्लुञ्चु श्वीभ्यश्च कृमृद्रुगिभ्यश्छन्दसि ग्रे रुहिभ्यश्छन्दसि चिन्ते पदः चिन्ते पदः दीपजनपदपूरिताकिप्यायिभ्योऽन्यतरस्याम् दीपजनबुधपूरितायिप्यायिभ्यो अचकर्मकर्तरि च कर्मकर्तरि दुःखश्च वश्च न रुदः नरुदः तपोनुतापे च तपोनुतापेच्च छिण्भावकर्मणोः चिन्भवकर्मणोः सार्वधातुके यक् सार्वधातुके यक् कर्तरि शप् कर्तरि शप् विवादिभ्यश्यन् वाद्भ्यश्चन्
वा भ्राश ब्लाश भ्रमु क्रमु क्लमु तसी त्रुटि लशः va bhrasha blasha brahmu kramu kvamu trasi truti lachaha यशो नपसर्गात् yasonupasargat संयसश्च yasascha स्वादिभ्यश्नुः shvadbhyasnuhu श्रुवश्च च pruvashracha अक्षोण्यतरस्याम् shonyatrasyam वयं दिवादिगणधातूनां सार्वधातुकलकाररूपाणि पश्यामः स्म गतवर्गे अस्माभिः पूर्वं दृष्टम् अदुपदा धातवः इतोपदा धातवः उदुपदा धातवः अपि केचित् धातवः दृष्टाः गतवर्गे तेषां सार्वधातुकलकाररूपाणि अपि कृतवन्तः अहं चिन्तयामि यत् यानि सूत्राणि अस्माभिः अधीतानि तानि सर्वाणि भवान् रामः च यदा अवकाशः मिलति तदा भवन्तः सर्वे पठन्ति अनुसरन्ति च इति चिन्तयामि सूत्र अध्ययनं प्रतिदिनं कर्तव्यम् यानि सूत्राणि अधीतानि तानि प्रतिदिनं किञ्चित् किञ्चित् सूत्राणि प्रतिदिनं पठितव्यानि अधीतानि सूत्राणि सूत्रस्य कण्ठस्थीकरणमपि आवश्यकं कृपया कुर्वन्तु यदा समयः मिलति तदा कृपया कुर्वन्तु इदानीं गतवर्गे क्षुब्ध धातुपर्यन्तं दृष्टवन्तः सार्वधातुकलकाररूपाणि दिवादिगणस्य धातूनाम् इदानीं तुब् भवान् वदतु वाचस्पति भवानेव अस्ति रामः न दृष्टं किम् अभवत् तस्य तुब हिंसायां तस्य रूपं वदतु this is parasmaipadi तुब धातु परस्मैपदी है परस्मैपदी tubhyati यति tubhyat तुभ्यत् tubhyatu तुभ्यत् यतु tubhyatu tubhyat ये तद्वत् पुष् धातु पुष्टौ एतदपि परस्मैपदी धातु पुष्टौ हर्ष pushyati पुष्यति pushyat अपुष्यतु pushyatu पुष्यतु pushyet पुष्येत् शोषणे न शोषयति मारुतः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः इति भगवद्गीतायां चिन्तयामि चतुस्त्रिंशत् श्लोकः इति तत्र न शोषयति कथं न शोषयति रूपम् अस्ति प्रथमं एतस्य रूपं वदतु तदनन्तरं पश्यामः शोषणे वदतु परस्मैपदी धातुः एव शोषणे शुष् धातु रूपं pushyati pushyati शुष्यति pushyat pushyatu pushyet शुष्यति शोषयति इति गीतायामस्ति शोषयति कथं सिद्ध्यति रूपं शोषयति because there it is not divad gun न न न
न तु दिवादिगण धातु शोषयति रूपं कस्मिन् गणे वर्तते रूपं दृष्ट्वा वक्तुं शक्यते किल शोषयति चोरयति गणयति कथयति क्षालयति ताडयति तस्मिन् गणे वर्तते चुरादिगण धातु चोरयति दशम गण धातुरूपं किन्तु धातुः तु अस्मिन् गणे एव वर्तते तदादिगण धातुः एव शुष् धातु शोषयति प्रेरणार्थे धातोः निच् प्रत्ययं योजयित्वा कासेटिव् शुष् इत्युक्ते शोषणे टु ड्रै कास् टु ड्रै अशोषयति मारुतः मारुतः विल् न शोषयति न शोषयति विल् नाट् कास् दि आत्मा टु ड्रै अतः शुष् धातोः निच् प्रत्ययं योजयित्वा निच् प्रत्ययेन किं भवति अस्माभिः दृष्टम् निच् प्रत्ययेन यदि धातुः इगन्तः तर्हि वृद्धि आदेशः अत्र न तु इगन्तः अस्ति अन्ते व्यञ्जनमेव अस्ति उपदा ह्रस्वैक् उपदावर्णः अस्ति उकारः तस्य स्थाने ह्रस्वैकपदायाः उगन्तलघुपदस्य सूत्रेण प्रादेशः निच् इति प्रत्ययस्य अनुबन्ध लोपं कृत्वा इ अस्ति शोष् प्लस् इ शोषी शोषी इति किमभवत् शोषी इति सनाद्यन्ताः धातवः इति आतिदेशिकधातुः अनन्तरं किं करणीयं शप् प्रत्ययं योजयित्वा शोषी इति धातुः कस्मिन् गणे वर्तते वादिगणे ये धातवः नूतनधातवः सिद्ध्यन्ति ते वादि गणे अन्तर्भवति इति ज्ञातव्यम् अतः शप् योजयित्वा तेन किं भवति इगन्तस्य गुणादेशः शोषे अनन्तरम् अयादिसन्धि शोषै शोषय शोषयति इति रूपं शोषयति मारुतः इति गीतायाम् अस्ति अवगम्यते किम् Yes. तृष् धातोः रूपं वदतु तृष् धातुः तुष् धातुः क्षम्यतां तुष् टु प्लीस् साटिस्फै तोषः सन्तोषः प्रीतौ Tushyati. तुष्यति Tushyat. तुष्टः तुष्यत Tushyatu. तुष्यतु Tushyet. तुष्येत् आत्मन्येव आत्मना तुष्टः सन्तुष्टः तुष् प्लस् त प्रत्ययं योजयित्वा आर्धधातुक चित् अतः चित् प्रत्ययत्वात् अङ्गकार्यं न भवति तु तो न भवति तुष् एव अनन्तरं किं भवति ष्टुत्वसन्धिः भवति तेन तुष्टः तुष्ट सन्तुष्टः आत्मन्येवात्मना तुष्टः स्थितप्रज्ञः तथा उच्यते इति अस्ति गीतायां तुष्टः सन्तुष्टः इति रूपम् दुष् धातु वैकृत्ये अर्थे दुष् धातुः रूपं Dushyati. दुष्यति Dushyat. दुष्यत् Dushyatu. Dushyet. दुष्येत् अत्र दुष् धातुः अस्ति दुष् धातुः दुष् धातु दुष्यति दुष्यतः दुष्यन्ति इति रूपम् कः अर्थः धातोः वैकृत्ये वैकृत्ये इत्युक्ते किम्
कृत्य कृत्ये इत्युक्ते करणं कृत्ये डन् वै कृत्ये विपरीत करणं कृत्ये इत्युक्ते किञ्चित् कार्यं करोति तत्तु अधर्मकार्यं पापकार्यं तेन पापमेव लभते वै कृत्ये दूषयति अथवा टु मेक् सम्थिङ्ग् इम्प्योर् इत्यर्थः अनन्तरं व्युष् दाहे टु बर्न् दाहे अर्थे व्युष् धातु वदतु अस्य रूपं Dushyati. व्युष्यति औ Vyushyat. औद्युष्यत् Vyushyatu. हम्म, Vyushyat. विषये धातुः व्युष् धातु व्युष् धातु दाहे दाहे इत्युक्ते किं टु बर्न् तप् दाहे तद्वत् व्युष्यति अनन्तरं यदा व्युष् एव विभागे अर्थे अपि धातुः अस्ति अस्मिन् गणे एव तस्य रूपमपि समानरूपम् एव पश्यति अव्युष्यत् इत्यर्थः दीयते व्युष् धातुः समानरूपमेव प्लुष् तदपि दाहे अर्थे प्रयुज्यते प्लुष् तस्य रूपं Dushyati. प्लुष्यति प्लुष्यति Plushyat. Plushyatu. Plushyat. प्लुष्येत् रुष् धातु रुष् रुषा हिंसायां द सेन्स् आफ् अर्ट् पीडायां हिंसायां तेन किं रूपं Rushyati. दृश्यति दृश्यति Arushyat. अरुष्यत Rushyatu. दृश्यतु Rushyat. दृश्येत् उस् धातु संश्लेषणे संश्लेषणे कुस् धातु अस्य धातोः अर्थः संश्लेषणम् इत्युक्ते आलिङ्गनम् अथवा एम्ब्रेस् टु सराउण्ड् आवरणम् आवृतः इत्यर्थः संश्लेषणं सराउण्ड् गेट् टुगेदर् संश्लेषणं वदतु रूपं Syati. पुष्यति Kusyat. Kusyatu. Kusyet. पुस् धातु पुस् इति उत्सर्गे पुस् धातु उत्सर्गे अर्थे प्रयुज्यते उत्सर्गे अर्थे इत्युक्ते उत्सर्ग इत्युक्ते किम् उत्सर्ग टु वामिट् टु एमिट् टु वामिट् उत्सर्ग उत्सर्ग इस् नाट् वामिट् क्षम्यतां to emit discharge through discharge could be anything discharge understand what it is sir rupam Dusyati. pusyati abusyat vadu Pusyat. Pusyat. Pusyatu. Pusyet. pus dhatu kandane ityukte to divide to split kandane Pusyati. परस्मैपदी रूपं पुष्यति Pusyat. Pusyatu. Pusyet. पुष्येत् श्नुस्सु श्नुसु इति धातुः अस्ति अदने अर्थे अदर्शने अर्थे अपि अस्ति श्नुस् धात्वादेः शः सः तेन सकार अनन्तरं निमित्त अपाये नैमित्तिक अपायः तेन स्नुस् स्नुस् धातोः रूपं वदतु Snusyati. धात्वादेः शः सः अस्य सूत्रस्य का Snusyati. संख्या 61
64 है, 64 क्यों? 6164. स्नुष्यति अस्नुष्यत्। Snusiatu. हम्म, Snusiet. शुः तदपि सुः इति धात्वादेः शः सः इति सूत्रेण भवति। तस्य अर्थः चक्यर्थे। चक्यर्थे इत्युक्ते टु पुट् अप् वित्, टालरेट्। चक्यर्थे वदतु रूपम्। Suhyati. सुः यति Suhyat. Suhyatu. Suhyet. दृह जिघांसायां दृग् धातु। वयं दृष्टवन्तः अस्य धातोः रूपं कुत्रचित् अस्माभिः दृष्टं। कुत्र स्मर्यते किम्? कुत्र? Druha shluha sniham. सम्यक् उक्तं। वा दृह मुख श्लुख श्निहा। तत्र दृष्टं तेन किं भवति? वा दृह घत्वपक्ष अभावे ढत्व आदेशः भवति। घकारस्य घकार आदेशः पदान्ते जलिवा घत्वपक्ष अभावे ढत्व आदेशः। तेन रूपाणि त्वभिः दृष्टं, सुबन्तरूपाणि अपि दृष्टं, धातोः रूपमपि दृष्टं। ताप्रत्ययं योजयित्वा दृग्ध द्रूढ इति रूपाणि दृष्टम्। यानि क्रियारूपाणि वदतु। धातु Drudyati. दुर्गति, Druhyat. अदृग्यत, Druhyatu. दृग्यतु। Druhyet. ये तद्वत् मुग् धातु अपि वैचित्ये मोहनं मुह्। स्नुग् धातु उद्गिरणे गिरण तदपि एतावदेव। मुग् धातोः रूपं Muhyati. यति। तेन मुह्यन्ति जन्तवः। तेन मुह्यन्ति जन्तवः अस्ति गीतायां। जन्तवः मुह्यन्ति। बीइंग्स् आर् deluded। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। मुह्यति भवतु। मुह्यति Muhyat. मुह्यत। Muhyatu. Muhyet. विष्णु अत्रापि धात्वादिश्वासः तेन निमित्तापाय निमित्तिकापायति। परिभाषा अस्ति। तेन तया मूर्धन्यकारस्यापि दन्तनकारः उद्गिरणे। उद्गिरणम् इत्युक्ते वामिटिङ्ग्। धातुः उत्पूर्वक भवतु। तेन किं रूपम्? Snuhyati. स्नुग्यति। Snuhyat. Snuhyatu. Snuhyet. इदुपदा धातवः समाप्तः। इदानीं ऋत् उपदा धातवः। ऋत् ऋतुपद धातवः। ऋतुपद धातवः समासे ऋतुपद ऋतुपद धातवः। सृज् इति धातुः तदपि अस्माभिः कुत्रचित् दृष्टम्। भ्रश्च भ्रश्च सृज अस्ति किल? आत्मनेपदी धातुः
अनिच् धातुः सृज अत्र उपधावर्णः ऋकारः अतः ऋतुपदा धातवः हलादि सार्वधातुक पित् प्रत्यये परे किं भवति हलादि सार्वधातुक पित् प्रत्यय कुत्र अस्ति हलादि सार्वधातुक पित् प्रत्यय धातुः तु आत्मनेपदी धातुः अतः अंगकार्य हाँ? अंगकार्य अंगकार्य could have in अंगकार्य the अंगकार्य could have in the upada. कुत्र अस्ति हलादि सार्वधातुक प्रत्ययः आत्मनेपद प्रत्यये ते इते अन्ते से इते द्वे ये मगे मगे लट्लकारे अथवा तकारात् Ah, त ah. आतां So च तास् आताम् इट् मगे मगे कुत्र अस्ति पित् प्रत्ययः ah, नास्ति एव किल okay, okay. आत्मनेपदप्रत्ययानां पित्वं नास्ति अतः अनादि सर्वदा सार्वधातुक पित् प्रत्यय इति नास्ति तदेव अत्र लिखितम् अथवा स्विच लाइक धातु आत्मनेपदप्रत्ययः cannot have अनादि सार्वधातुक पित् प्रत्यय but it can have अजादि सार्वधातुक पित् प्रत्यय तो लोट लकार विषय लोट लकार आड उत्तमस्य पिच्छ तेन परस्मै पद धातु नाम उत्तम पुरुष धातु रूपाणां प्रत्ययः पित्वं भवति किल आनीयाव आम तद्वत् आत्मनेपदे अपि भवतु अत्र सार्वधातुक पित् प्रत्ययः नास्ति ओके क्षम्यतां तदेव उक्तम् अत्र नृति धातु तत्र ईकारः इति वर्णः तेन नृत् इति धातुः परस्मैपदी अकर्मक धातुः तस्य रूपं किं भवति लोट् नृत्यतु लोट् रूपं नृत्यतु नृत्यतु नृत्य प्लस लोट् नृत्यतु नृत्यतां नृत्यतु प्रत्तकारे नृत्यति नृत्यतः नृत्यन्ति अत्र वक्तुं शक्यते अनादि सार्वधातुक पित् प्रत्यये अत्रापि यद्यपि अत्रापि किं भवति यद्यपि प्रत्ययः तिप् प्रत्ययः पित् प्रत्ययः तथापि अङ्गकार्यं न भवति अदन्त अङ्गत्वात् तिङ् प्रत्ययानां कृते अङ्गं तु अङ्गस्य अन्त्यवर्णः अकारः अतः अदन्त अङ्गः अदन्त अङ्गम् अदन्त अङ्गस्य अदन्त अङ्गस्य किं सन्धिकार्यं भवति गुणसन्धिकार्यं न भवति एव अतः नृत् प्लस या नृत्य नृत्य इति रूपम् अङ्गम् अस्ति तिङ् प्रत्यये कृते नृत्य अन्त्यवर्णः अकारः न तु इक् वर्णः पूर्ववर्णः न तु इक् वर्णः अतः अङ्गकार्यं न भवति केवलं प्रत्ययं योजयित्वा एव नृत्यतु इति रूपम् शनपि सार्वधातुक प्रत्यय किन्तु अपित् अपित्वात् नित्वत् भवति अतः ऋकारस्य स्थाने रेपादेशः न भवति किल नृत्यतु लोट्लकार विषये लोट्लकार वदतु लोट्लकार सार्वधातुक अपित् प्रत्ययः सार्वधातुक सार्वधातुक अपित् प्रत्ययः अस्ति वा लोट्लकारे सार्वधातुक अपित् प्रत्यये परे वदतु कः सः प्रत्ययः लोट्लकार प्रत्ययः हलादि सार्वधातुक प्रत्ययः lot sarvada बताओ lot हम्म tu tam तो ताम अलादि ताम tam अलादि ta on not तू ताम तू पित् प्रत्यय ताम हलादि अपित् न तु अन्तु ta ताम एव
अनन्तरं मध्यमपुरुषे एकवचनप्रत्ययस्य तु लोपः भवति। तं हलादि हम्म, सार्वधातुक पित् त हलादि त, सार्वधातुक पित्। अनन्तरं अ, तोतामन्तु तन्त आनि आनि तु अजादि सार्वधातुक पित् आनि आव अम सार्वधातुक पित् न तु अपित्। अतः सार्वधातुक अपित् प्रत्यय उदाहरणं लङ् लकार उदाहरणार्थं तत्र अस्ति उत्तमपुरुषाय एकवचनं त तावन्त थास् अथाब्ध्वम् अनन्तरम् इट् वहि वहि एतत् सर्वे हलादि सार्वधातुक अपि। अतः तृप् प्लस् लङ् प्रथमपुरुष एकवचनम् अतृप्य गणवचनं योजयित्वा ता इति सार्वधातुक हलादि सार्वधातुक अपि प्रत्ययात् तेन अङ्गकार्यं न भवति। अतृप्यत इति रूपम्। अजादि सार्वधातुक पित् प्रत्यये अजादि सार्वधातुक पित् प्रत्ययः वदतु। परस्मैपद प्रत्ययानां मध्ये कः प्रत्ययः अजादि सार्वधातुक पित् वदतु। सार्वधातुक पित् हम्म अजात् आनि आव आम लङ् लकार विशेष लङ् लकारः पूर्व उदाहरण लङ् लकारः अतृप्यत। लं लङ् अथवा लोट् अपि भवति लोट् ओके क्षम्यतां लोट् लोट् तु आनीयाव आम सम्यक् वदति। लोट् लकार विषये उत्तमपद प्रत्ययाः षट् प्रत्ययाः अजादि सार्वधातुक पित् प्रत्ययाः आनीयाव आम तेन किं भवति वृत्त प्लस् इ कर्तरि सार्वधातुके शप् दिवादिभ्यः शन् इति सूत्रेण शन् भवति। अनन्तरं वृत् प्लस् शन् वृत्य इति अदन्ताङ्ग प्रत्ययः तु प्रत्ययः सार्वधातुकं भवतु अथवा धातुकम् अङ्गकार्यं न भवति एव किन्तु अन्य कार्यं अन्य किं लोट्लकारविषये प्रत्ययानां परिवर्तनं भवति किल तत् कृत्वा इतः आत्मनेपदानां टेर् इति सूत्रेण ये अनन्तरम् एतः ऐ सूत्रेण ऐ इदानीं किं करणीयम् आट् आगमनं कृत्वा आट् प्लस् ऐ आट् प्लस् ऐ आटै तकारः तु इत्वर्णः तत्तु ऐ एव अतः वृत्यै इति रूपम् अवगम्यते। आट् आगमः अपि भवति अजादिधातूनाम् अजादिप्रत्ययानाम् आट् आगमः भवति अनन्तरम् आटस्य वृद्धि सूत्रेण आ प्लस् ऐ ऐ भवति तेन वृत्यै इति रूपम्। तद्वत् अजादि सार्वधातुक अपित् प्रत्यये परे भृशु धातोः भृश् धातोः एतदपि अस्मिन् गणे एव वर्तते भृश् प्लस् शन् प्लस् जि जि इति युक्ते अन्ति अस्माभिः लिङ् लकारः अत्र कृतः लिङ् लकारविषये ज्यूस् इत्युक्ते यूस् भवति यासुटासनं कृत्वा अनन्तरं यूस् तेन किं भवति या इत्यत्र स्थाने अतो ययः सूत्रेण इय लोपो व्योर्बलि इति सूत्रेण क्षम्यतां तत्तु न भवति परवर्णः तु पल्वर्णः तथा यकारः अस्ति एव तेन एव भवेयुः ईयुः इति रूपम् अस्ति भृश्य प्लस् ईयुः भृश्येयुः इति रूपम्। लोट् लकार मध्यमपुरुष लोट् लकार उत्तमपुरुष सारी प्रथमपुरुष लघुवचनं भृश्येयुः तत्र एव अजादि सार्वधातुक अकृत् प्रत्ययः अस्ति तत्र एव अस्ति अजादि सार्वधातुक क्षम्यताम् अजादि सार्वधातुक
सर्वे प्रत्ययः अजादि सार्वधातुक एव लिङ् लकार विषये ईति ईताम् इयुः ईहि ईतम् ईत इयम् इव इम परस्मै पद प्रत्ययः भवतु आत्मनेपदः भवतु सर्वत्रापि अपित् एव अपित्वम् अस्ति सार्वधातुक लिङ् प्रत्ययानाम् अतः सार्वधातुक अपित् इत्युक्ते सर्वे प्रत्ययाः लिङ् लकार प्रत्ययाः सार्वधातुक अपित् एव अतः एव अत्र एकमेव उदाहरणं कृतमस्ति प्रथमपुरुषस्य बहुवचनरूपं तस्य रूपं दृश्येषु इति रूपम् अवगम्यते आम् न वा Uh, अंडर्स्टाण्ड् एनी डौट् no, no doubt. इदानीं दिवादिगणस्य अन्ये ऋत् उपदा धातवः उदाहरणार्थम् अत्र पश्यतु धातुः अस्ति ऋतु इति धातुः सृज् धातुः सृज इत्युक्ते क्रियेट् विसर्गे इति अर्थे प्रयुज्यते तस्य रूपं वदतु धातुः आत्मनेपदी धातुः सृज्यते, सृज्यते सृज्येत, असृज्यत, सृज्यत सृज्यताम्, सृज्यत सृज्यताम् सृज्येत, वृतो धातु वर्णे वदतु परस्मैपदी और आत्मनेपदी। आत्मनेपदी वृत्यते, वृत्यते सम्यक् वृधातोः रूपं वृत्यते वृत्यते वृत्यत, अवृत्यत वृत्यताम्, वृत्येत, वृत्येत नृति धातुः ईदित् धातुः इदितो नुम् धातोः। न न न न तत्तु इदितो नुम् धातुः अत्र Okay, ईकारः understand. ईकारः इत्वर्णः तस्य कः विशेषः वदतु अस्माभिः दृष्टम् शुक्रवासर कक्षायां दृष्टम् ईकारः ईदित् वर्णानां धातूनां विषये निष्ठाप्रत्ययः अनिट् भवति श्वीदितो Okay, अनिट् अतः न इटः न भवति नृत्तवान् एव रूपम् गात्रविक्षेपे गात्र इत्युक्ते अङ्गानि विक्षेप इत्युक्ते स्केटरिङ्ग् अङ्गविक्षेप तदेव नृत्यः तदेव नृत्यं गात्रविक्षेपे अर्थे धातुः नृत् प्रयुज्यते तस्य रूपं वदतु परस्मैपदी धातु नृत्यति, नृत्यत्, नृत्यतु, नृत्येत्, ऋदो धातु वृद्धौ अर्थे प्रयुज्यते रूपम् अस्ति ऋद् इति धातुः तस्य रूपं परस्मैपदी धातुः ऋध्यति, ऋद्यति ऋध्यत्, अरुध्यत् ऋध्यत्, चिन्तय चिन्तनं कुरु महोदय अजन्त धातुः
अच्छा अजादिधातुः अतो अन्त तेन आट् आगमः भवति अनन्तरं वृद्धिः अपि किल आट् आगमः भवति अनन्तरं किं करणीयम् आ प्लस् ऋ आर्द्यत इति रूपम् आद्यत अवगम्यते लोट् रूपं वृज्यतु वृज्येत गृदु धातुः अस्ति गृद् धातु तस्य रूपं वृद्ध्यति गृध्यति गृध्यत अगृध्यत अनन्तरं गृध्यतु गृध्यतु गृध्येत गेत् भवतु अनन्तरं तृप प्रीणने तृप् धातु तृप्यति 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 तृप्यत अतृप्यत तृप्यतु तृप्येत तृप्येत् अनन्तरं धातुः अस्ति हर्षमोहनयोः धातुः दृप् धातुः तदपि एतावदेव धातुः अस्ति दृप् धातुः तस्य रूपं दृप् तस्य अर्थः प्रीणने दृप् हर्षमस्य सारी तदस्ति हर्ष इत्युक्ते हैप्पिनेस् मोहनयोः रूपं वदतु दृप्यति दृप्यति दृप्यत अदृप्यत दृप्यतु दृप्येत दृप्येत् अनन्तरं धातु ब्रश ब्रशु अधः पतने फालिंग डाउन ब्रश धातुः अस्ति तस्य रूपं दृश्यति दृश्यते अधः पतने टू फॉल टू मूव जिटेट दृश्यति दृश्यसि दृश्यत अदृश्यत दृश्यतु दृश्यतु दृश्येत दृश्येत् दृश धातुः दृश धातुः वृष धातुः इति रूपं वृष परणे अस्य रूपं दृश्यति एतावदेव एव दृश्यति दृश्यत अदृश्यत् अवृष्यत अवृष्यत वृष्यतु दृश्यत
अवृष्यत् अवृष्यत् Rishit. पश्यतु पश्येत् अनन्तरं धातुः अस्ति कृष् कृश कृश इत्युक्ते तनूकरणे कृशः इति भाषायां प्रयुज्यते कृशः इत्युक्ते लीन् थिन् फेलो तनु तनूकरन् टु मेक् इट् लीन् रूपं वदतु अतः रूपं Rishyati. दृश्यति अकृष्यते Krishya. अनन्तरं Krishyati. Krishyet. तनुकरणे अनन्तरं किम् अस्ति अत्र पश्यतु ईदृशाम् ईदृशाम् इति औपदेशिकधातुः आतिदेशिकरूपं औपदेशिकधातोः रूपं ईदृशाम् अनुबन्धलोपनं कृत्वा धातोः रूपं किम् अजस्ट् Itrish. तृश् एव नितृश् कथं भवति आदिः ङीटु डवः ङि इत् वर्णः Okay. आ इति अनुनासिक अच् तदपि इत् वर्णः एव उपदेशे अजनुनासिक इत् इति सूत्रेण तदपि इत् संज्ञा भवति तस्य लोपं कृत्वा तदृश् एव रूपम् तस्य रूपं किम् Rishyati. दृश्यति This ni is not indicating Atmanepada. न न न डुक्रिङ्करणे इति अत्र पश्यतु वाचस्पति डुक्रिङ् अत्र ञकारः इत् वर्ण यदि ञकारः इत् वर्णः तर्हि धातुः ञित् धातुः भवति अत्र ञि एव अस्ति ञकार प्लस् इ न तु केवलं ञकारः ञकारः अन्ते अन्ते भवितव्यः धातोः यदि धातुः ञित् धातुः तर्हि उभयपदी भवति स्वरितः ञितः क्रियायां क्रिया त्वरितः ङितः कर्तव्यप्राये क्रियाफले तेन परस्मैपदप्रत्ययः परगामी क्रियाफले परस्मैपदी प्रत्ययः यदि धातुः ङित् धातुः यथा अत्र ञकारः ङित् वर्णः ङित् धातुः तेन उभयपदी भवति धातोः परस्मैपदप्रत्ययः वा अथवा आत्मनेपदप्रत्ययः वा भवति किन्तु अत्र ङि अस्ति न तु व्यञ्जनं ञकार प्लस् ङि एव ङित् वर्णः आदिः ङीटु डवः उपदेशे आदि आदि रूपेण ङी धातुः ङी टु डु अत्रापि डुक्रिङ्करणे डु इत् वर्णः किल Yes. ङी as a unit here it is not a unit it is just a varna letter व्यञ्जनम् एतत् न तु ङित् भवति पश्यतु ञकारः इत् वर्णः अतः ङित् भवति अत्र ङित् कुत्र धातोः ङी एव अस्ति ङित् कृत्वा ङी इत् यस्य सः तर्हि तत्तु कथं भवति ङीत् भवति किल ङी इत् यस्य सः अंडर्स्टाण्ड् Yes. अतः दृश् एव अनन्तरं हृष हृष् हृष इति धातोः धातुः तुष्टवर्ते प्रयुज्यते हृष् रूपं हैप्पी हैप्पिनेस् हर्ष अथवा हर्ष रूपं किम् हृष्यति Rishyati. अङ्गकार्यं न भवति अत्र
अनन्तरम् हृष्यत् अहृष्यत् हृष्यतु हृष्यतु हृष्येत् ये अन्तिमधातुः अस्ति वृष वृष तितिक्षायाम् द सेन्स् ऑफ तितिक्षा टू पुट अप टू एंड्योर वृष रूपं किं मृष्यति दृश्यति अनन्तरं मृष्यत् मृष्यतु हम्म, मृष्येत् इति अत् उत् उपदा धातवः भवतु एते धातवः उत् उपदा धातवः अस्मिन् गणे केचित् विशेषधातवः सन्ति अवशिष्टधातवः अपि अस्ति तत्तु शेषधातवः तद् आगामिकक्षायां पश्यामः केचित् अस्मिन् गणे विशेषधातवः सन्ति यथा पश्यतु विशेषधातवः इत्युक्ते विशेषधातवः अहं लिखामि पश्यतु त्रसि त्रसि इति धातुः उद्वेगे अर्थे प्रयुज्यते तस्य रूपं त्रसि त्रस् वदतु धातोः रूपं किम् त्रस्यति आ? त्रस्यति त्रस्यति त्रस् प्लस् प्रत्ययं योजयित्वा त्रस्य इति रूपं किल अतः त्रस्यति भवतु सम्यक् उक्तम् अनन्तरम् अन्यरूपम् अस्ति तद् अस्माभिः दृष्टम् कुत्र त्रसि त्रुटि वशः आ? something त्रसि त्रुटि सम्यक् वशः उक्तं वाभ्राश ब्लाश भ्रमु क्रमु क्लमु त्रसि त्रुटि वशः द्विवादिगणे वर्तमानस्य अस्य धातोः षन् प्रत्ययः कर्तरि सार्वधातुके प्रत्यये परे विकल्पेन भवति षन् प्रत्ययः विकल्पेन भवति षन् प्रत्ययं योजयित्वा त्रस्यति इति रूपम् नो चेत् किं रूपम् अन्यरूपं किम् अन्यरूपं तु षन् त्रसति प्रत्ययः विकल्पेन भवति नो चेत् शप् शप् भवति शप् भवति तेन रूपं त्रसति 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 त्रस् प्लस् य त्रस तेन रूपं भवति त्रसति त्रसति इति रूपम् एतत् अस्माभिः दृष्टं वाभ्राशब्लाश तत्र तस्मिन् सूत्रे दृष्टम् त्रसि इति धातु अनन्तरं यसु प्रयत्ने अर्थे धातुः प्रयुज्यते अस्य रूपं यस् वदतु यस् यस् प्लस् दिवादिगण यस् यस्य धातुः यस्यति यस्यति अस्य धातोः अपि अन्यरूपम् अस्ति किं तत् तदपि दृष्टम् सूत्र अस्ति सूत्रं पश्यतु सूत्रपाठे एक सप्ततितमसूत्रं किं तत् यशोनुपसर्गात् यस् धातुः अनुपसर्गात् यस् धातोः कर्तरि सार्वधातुके प्रत्यये परे षन् विकल्पेन भवति विकल्पेन षन् भवति षन् न भवति चेत् किं भवति शप् श शप् भवति शप् भवति भवति शप् भवति क्षम्यतां शप् तेन रूपं
यस यस्यति इति एकं रूपं Yes. यसति इति अन्यं रूपं जनी इति धातुः अस्ति अस्मिन् गणे मुख्यधातुः प्रादुर्भावे in the sense of giving birth प्रादुर्भावे जन् इति धातोः रूपम् अस्य धातोः रूपं किं वदतु Janya. न तु जन्य न जन्य जन् धातोः रूपं जा भवति आत्मनेपदी धातु तेन जायते कथं भवति पश्यतु एतत् एतत् उक्त्वा अद्य कक्षां समापयामः जन् प्लस शन प्लस ते षित् प्रत्यये परे जन् तत्र अकारस्य आकारादेशः भवति अनन्तरम् अ प्लस अ सवर्ण दीर्घसन्धिः जा तेन जायते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अस्ति गीतायां जायते न जायते इट्स् नाट् बोर्न् जिवादि जायते तत्र सूत्रमस्ति किं सूत्रं जन खन क्षम्यतां न्याजनोर्ज क्षम्यतां मया किम् उक्तं जन् इति अस्ति किल तत्र जन् न्याजनोर्ज इति सूत्रेण जन् धातोः स्थाने जा आदेशः भवति तेन जायते तद्वदेव ज्ञाधातुः अपि ज्ञाधातुः नवमगणधातुः क्रयादिगणधातुः तत्र ज्ञा प्लस श्ना प्लस तेत् तत्रापि किं भवति ज्ञाधातोः स्थाने जा आदेशः तेन जानाति तद्वत् अत्रापि जन् धातुः अस्ति तत्र स्थाने जा आदेशः भवति सूत्रमस्ति ज्ञा जनोः जा इत्युक्ते ज्ञाधातोः तथा जन् ज्ञाधातुः क्रयादिगणधातुः जन् धातुः दिवादिगणधातुः चिति प्रत्यये परे तस्य स्थाने जा आदेशः भवति तेन जायते इति रूपम् सूत्रं तत्तु पश्यामः आगामिकक्षायां तत् सूत्रं किं सूत्रं कथं भवति सूत्र पदविच्छेद सर्वं पश्यामः ओके स्टॉप हियर Okay. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ प्लीस् सी 7379 ज्ञाजनोर्जा जन ज्ञाजन इति एतयोः जादेशः भवति ओके विल सी क्लास इंडी Dhanyavad. धन्यवादः